श्रीमद्देवी भागवतम तृतीय स्कंद प्रथमोऽध्यायः। जनमेजय उवाच भगवान् भवदा प्रोक्तं यज्ञमम्बाविदं महत् सा काकदं समुत्पन्ना पुत्रकस्माच्च किं गुणाम् कीदृशश्च मकस्तस्याः स्वरूपं कीदृशं तदा विधानं विधिवद् ब्रूहि सर्वज्ञोऽसि दयानिधे ब्रह्माण्डस्य तदोत्पत्तिं वद विस्तरतस्तदा यदोक्तं यादृशं ब्रह्मन् अखिलं वेत्सि भूसुर ब्रह्मा विष्णुश्च रुद्रश्च त्रयो देवा मया श्रुताः सृष्टिपालन संहारकारका सद्गुणास्त्वमीं स्वतन्त्रास्ते महात्मानः पाराशर्यवदस्व मे आहोस्वित्परतन्त्रास्ते श्रोतुमिच्छामि साम्प्रतम् मृत्युधर्माश्च तेनो वा सच्चिदानन्दरूपिणः अधिभूतादिभिर्युक्तान वा दुःखैस्त्रिदात्मकै कालस्य वशगानो वा ते सुरेन्द्रा महाबलाः कथं ते वै समुत्पन्ना कस्मादिदिच्च संशयः हर्षशोकयुधा ते वै निद्रालस्य समन्विताः सप्तधातुमयास्तेषां देहा किं वान्यदा मुने कैर्द्रव्यर्निमिर्तास्ते वैकैर्गुणैरिन्द्रियैस्तदा भोगश्च कीदृशस्तेषां प्रमाणयायुषस्तदा निवासस्थानमपेक्ष्यां विभूतिं च वदस्व मे श्रोतुमिच्छाम्यहं ब्रह्मन् विस्तरेण कदामिमम् व्यास उवाच दुर्गमप्रश्नभारोऽयं कृतो राजं स्वयाधुना ब्रह्मादीनां समुत्पत्तिः कस्मादिति महामते एतदेवं मया पुत्र पृष्टोऽसौ नारदो मुनिः विस्मितप्रत्युवाचेदम् उत्थितः शृणु भूपते कस्मिंश्चित् समये चाकं गङ्गातीरे स्थितं मुनिम् अपश्यं नारदं शान्तं सर्वज्ञं वेदवित्तमं दृष्ट्वाकं मुदितो भूत्वा पादयोरपदं मुनेः तेनाज्ञप्तः समीप्येस्य संविष्टस्य वरासने श्रुत्वा कुशलवार्तां वै तमप्यर्चं विदेसुतं निर्विष्टं जाह्नवीतीरे निर्जने सूक्ष्मबालुके मुनेति विततस्यास्य ब्रह्माण्डस्य महामते कर्ता परमप्रोक्त तन्मे ब्रूहि विधानदः कस्मादेतत् समुत्पन्नं ब्रह्माण्डं मुनिसत्तमा अनित्यं वा तदा नित्यं तदा चक्ष्वधि द्विजोत्तमाम् एककर्त्यकमेतद्वा बहुकर्तृकमन्यदाम् अकर्त्यकं न कार्यं स्वाद् विरोधोऽयं विभाति मे इति सन्देहसन्दोहे मग्नं मां तारयाधुना विकल्पकोटिकुर्वाणं संसारेऽस्मिन् प्रविस्तरे ब्रुवन्ति शङ्करं केचिन् मत्वा कारणकारणं सदाशिवं महादेवं प्रलयोत्पत्तिवर्जितम् आत्मारामं सुरेशं च त्रिगुणं निर्मलं करं संसारतारकं नित्यं सृष्टिस्थित्यन्तकारणम् अन्ये विष्णुं स्तुवन्त्येनं सर्वेषां प्रभुमीश्वरं परमात्मनाम व्यक्तं सर्वशक्तिसमन्वितम् मुक्तिदं मुक्तिदं शान्तं सर्वादि सर्वतोमुखं व्यापकं विश्वशरणम् अनादिनिधनं हरिं दातारं च तदा चान्ये ब्रुवन्ति सृष्टिकारणं तमेव सर्वतेतारं सर्वभूतप्रवर्तकम् चतुर्मुखं सुरेशानं नाभिपद्मभवं विभुं स्रष्टारं सर्वलोकानां सत्यलोकनिवासिनं दिनेशं प्रवदन्त्यन्ये सर्वेषं वेदवादिनः स्तुवन्ति चैव गायन्ति सायं प्रातरदन्त्रिदाः यजन्ति च तदा यज्ञे वासवं च शतक्रतुं सहस्राक्षं देवदेवं सर्वेषां प्रभुमुद्भणम् यज्ञाधीशं सुराधीशं त्रिलोकेशं सजीपतिं यज्ञानां चैव भोक्तारं सोमपं सोमपप्रियं वरुणं च तदा सोमं पावकं पवनं तदा यमं कुबेरं धनदं गणाधीशं तदा परे हेरम्बं गजवक्त्रं च सर्वकार्यप्रसादकं स्मरणात् सिद्धिदं कार्यं कामदं कामगं परं भवानीं केचनाचार्याः प्रबन्धन्त्यखिलार्थगाम् आदिमायां महाशक्तिं प्रकृतिं पुरुषानुगाम् ब्रह्मैकता साभापन्नं सृष्टिस्थित्यन्धकारिणीं मातरं सर्वभूतानां देवतानां तदैव च
अनादिनिधनां पूर्णां व्यापिकां सर्वजन्तुषु ईश्वरीं सर्वलोकानां निर्गुणां सगुणां शिवां वैष्णवीं शाङ्करीं ब्राह्मीं वासवीं वारुणीं तदा वाराही नारसिंहीं च महालक्ष्मीं तदाद्भुतां वेदमादरमेघां च विद्यां भवदरोस्तिदां सर्वदुःखनिहन्त्रीं च स्मरणा सर्वकामदां मोक्षदां च मुमुक्षूणां कामदां च फलार्थिनां त्रिगुणातीतरूपां च गुणविस्तारकारकां निर्गुणां सगुणां तस्मा तां त्याद्यन्ति फलार्थिनः निरञ्जनं निराकारं निर्लेपं निर्गुणं किल अरूपं व्यापकं ब्रह्म प्रवदन्ति मुनीश्वराः वेदोपनिषदि प्रोक्ता तेजोमय इति क्वचित् सहस्रशीर्षा पुरुषः सहस्रनयनस्तदा सहस्रकरकर्णश्च सहस्रास्य सहस्रपात् विष्णोपादमदाकाशां परमं समुदाहृतं विराजं विरजं शान्तं प्रवदन्ति मनीषिणः पुरुषोत्तमं तदा चान्ये प्रवदन्ति पुरादिवः नैकोपीति वदन्त्यन्ये प्रभुरीशः कदाचन अनीश्वरमिदं सर्वं ब्रह्माण्डं निधि केचन न कदापि यज्जगदेतत्तचिन्तितम् सदैव वेदमनीशं च स्वभावोतं तसदेदृशम् आकर्तासौ पुमान् प्रोक्तः प्रकृतिस्तुत्तदाश्च सा एवं वदन्ति साख्यांश्च मुनयः कपिलादयः एते सन्देहसन्दोकाः प्रभवन्ति तदा परे विकल्पोपहतं चेदः किं करोमि मुनीश्वर धर्माधर्मविवक्षायां मनो मे स्थितं भवेत् को धर्म कीदृशो धर्म छिन्नं नैवोपलभ्यते देवा सत्त्वगुणोत्पन्नाः सत्यधर्मव्यवस्थिता पीड्यन्ते दानवै पापैः कुत्र धर्मव्यवस्थितः धर्मस्थिता सदाचाराः पाण्डवा मम वंशजाः दुःखं बहुविधं प्राप्ता तत्र धर्मस्य का स्थितिः अधो मे हृदयं ताद वेपतेतीव संशये कुरु मे संशयं चेतः समर्थोऽसि महामुने त्राहि संसारवर्धेस्त्वं ज्ञानपोतेन मां मुने मज्जन्तं चोत्पतन्तं च मग्नं मोहजलाविले इति श्रीमद्देवी भागवते तृतीयस्कन्धे प्रथमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द थैंक यू।